জয় শ্রীকৃষ্ণ, রাধে রাধে। নমস্কার প্রিয় দর্শক বন্ধুগণ, আমাদের এই রুদ্রবাণী চ্যানেলের আরো একটি নতুন পর্বে আপনাদের সবাইকে জানাই স্বাগতম। আশা করছি আপনারা সকলে মূলত ভালো আছেন। বন্ধুরা, আজ পবিত্র শনিবার। আজকের এই পূর্ণ লগ্নে আমরা সকল সনাতনী ভাই বোনেরা মিলে শ্রবণ করব ন্যায়ের দেবতা কর্মফলদাতা শনি মহারাজের এক অন্যতম মহাপবিত্র মন্ত্র। আমাদের জীবনে অনেক সময় এমন কিছু পরিস্থিতি আসে যখন মনে হয় ভাগ্য আমাদের প্রকৃতপক্ষে সাথ দিচ্ছে না। কাজে বারবার বাধা, অকারণে আর্থিক ক্ষতি, মানসিক অবসাদ কিংবা দীর্ঘদিনের শারীরিক কষ্ট আমাদের জীবনকে দুর্বিষহ করে তোলে। শাস্ত্রমতে শনিদেব কঠিন শিক্ষক হতে পারেন, কিন্তু তিনি পরম দয়ালুও বটে। ন্যায়ের পথে চললে তিনি ভক্তকে দুহাত ভরে আশীর্বাদ করেন। তাই আজকের এই বিশেষ পরম দিনে আমরা বিশ্বাসের সাথে শ্রবণ করব শনি মহারাজের এক বিশেষ চমৎকারী মন্ত্র। এই মন্ত্র শ্রবণের মাধ্যমে আপনার জীবনের 7.5 বা ঢাইয়ার মতো অশুভ প্রভাব কেটে যাবে, শনি মহারাজের কৃপা বর্ষিত হবে এবং আপনার সৌভাগ্যের দ্বার খুলে যাবে এবং আপনি ফিরে পাবেন হারানো মানসিক শান্তি ও সাংসারিক সমৃদ্ধি। তো বন্ধুরা, এই মন্ত্রটি আপনারা কমপক্ষে 11 বার রীতিমতো শ্রবণ করবেন। এছাড়াও পূর্ব প্রান্তে মুখ করে বসে হাতে রুদ্রাক্ষের মালা ধারণ করে এই মন্ত্রটি শ্রবণ করবেন। তো বন্ধুরা, আজকের এই পবিত্র পর্বটি যদি আপনার মনোগত হয় অবশ্যই একটি লাইক দিয়ে কমেন্ট বক্সে পূর্ণ শ্রদ্ধা সহকারে লিখে যাবেন জয় ন্যায়ের দেবতা কর্মফলদাতা শনি মহারাজের জয়। শনি মহারাজের আশীর্বাদ পেতে এবং প্রতিদিন এমন আধ্যাত্মিক শক্তি লাভ করতে, এরকম মন্ত্রের আপডেট পেতে আমাদের এই রুদ্রবাণী চ্যানেলটিকে সাবস্ক্রাইব করে একটি লাইক দিয়ে পাশে থাকতে ভুলবেন না। তো চলুন আমরা এবারে সেই পবিত্রময় মন্ত্রটি শ্রবণ করা শুরু করি। ওম নমো ভগবতে বাসুদেবায়। জয় শ্রীকৃষ্ণ, রাধে রাধে। নীলঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম তম নমামি শনৈশ্চরম। নীলাঞ্জন সমাভাসং রবিপুত্রম যমাগ্রজম ছায়ামার্তণ্ড সম্ভুতম तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामर्तण्डसम्भूतं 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 तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्।